कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेंकटनाथाय श्रीनिवासाय ते नमः। नमो वेंकटेशाय। या देवी सर्वभूतेषु वाग्रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। महदिदं प्रमोदस्थानं यदद्य विश्व वैदिक विज्ञान सम्मेलनं वेंकटेश्वरस्य चरणकमलतले विश्वविख्यातस्य वैदिक विश्वविद्यालये अत्र कार्यक्रमस्य आयोजनं जायमानं वर्तते इति अस्य विश्वविद्यालयस्य आदरणीयाः कुलगुरवः मद्गुरवः आचार्याः श्रीमन्तः राणी सदाशिवमूर्तिगारु महोदयाः तथा च अस्याः सभायाः अध्यक्षं वहन्तः घनपाठिनः आदरणीयाः आचार्यवंशी महोदयाः एवमेव कार्यक्रमसंयोजकाः मत्पुरतः विद्यमानाः विख्याताः आचार्य रामसुब्रह्मण्यं महोदयाः एवमेव अत्र पुरतः विराजमानाः आचार्याः शतांशु महोदयाः एवमेव अन्ये च आचार्याः शोधच्छात्राः सर्वेभ्यः नमांसि भूयांसि। मद्विचारः जल संबंधी विचारः। प्राचीन काले जल ज्ञानं कथं कृतम् आचार्यैः तदद्यापि वर्तमाने अपि समाजे आधुनिके समाजे इति यद्वयं वदामः तत्रापि ते नियमाः कथं प्रायः 100% अद्यापि ते प्रासंगिकाः भवन्ति इति अहं किञ्चित् अत्र प्रयासमात्रं मया एका परियोजना स्वीकृता अस्ति। इंडियन नॉलेज सिस्टम AICT तः ए सर्वे ऑफ नेचुरल वाटर रिसोर्सेस ऑफ विदर्भ रीजन ऑफ महाराष्ट्र बेस्ड ऑन इंडियन दकारगल सिस्टम इति तत्र दकारगलं उदकं नाम जलम अर्गला नाम शिराः यथा उच्यते यत् ब्रह्मांडे यत् पिंडे तत् ब्रह्मांडे इति नाम यथा अस्माकं इदं पिंडं वर्तते नाम शरीरं वर्तते तथैव प्रपंचः विश्वोपि तथैव अस्ति इति यत् पिंडे तत् ब्रह्मांडे इत्यनेन अस्माभिः ज्ञातुं शक्यते। केवलं वाक्येन नैव यथा शरीरे 75% परिमितं जलतत्वं तथैव विश्वेपि 75% परिमितं जलतत्वम्। एवमेव पंचभूतेषु पृथिव्यप् तेजो वायुः आकाशः एतेषु पंच तत्वानि अपि अस्माकं शरीरे अपि सन्ति। तस्मात् एतादृशस्य एकस्य सामाजिक विषयस्य उपरि अस्माभिः आचार्यैः या दृष्टिः दर्शिता अस्ति तदर्थं अयं विषयः मया चितः। एतत्तु ज्ञायते एव जलं हि जीवनं यतः अस्माकं मानव कुलस्य मनुकुलस्य या प्रगतिः संजाता उत्पत्तिश्च संजाता सा केवलं जलसन्निकटे एव संजाता तस्मिन्नेव संजाता। यथा मनुकुलस्य प्रथम राजधानी अयोध्या सापि सरयू नदी तीरे वर्तते एवमेव मनुकुलस्य प्रथम विश्वविद्यालयः काशी गंगातीरे एव वर्तते। एवमेव लोक कल्याणार्थं प्रजापतिः यज्ञं समाचरत् सा त्रिवेणी संगमे। एवं यदि वयं पश्यामश्चेत् प्रत्येकमपि विशिष्टं किञ्चित् कार्यम् अथवा सृष्टिः उत्पत्तिः जलसन्निकटे एव जायमाना आसीत् अस्ति विद्यते च। तस्मात् तादृश विषयस्य उपरि अस्माभिः किञ्चित् चिन्तनम् अवश्यमेव करणीयं यतः तस्य प्रासंगिकता अस्ति। आपो अस्मान् मातरः इति ऋग्वेदस्य वचनं। यतः वैज्ञानिकाः वदन्ति H2O इति
परंतु अस्माभिः भारतीयैः जलस्य मातृस्वरूपं कल्पितमस्ति। तस्मात् आपो अस्मान् मातरः इति वेदेषु एव इदं वचनम् अस्ति। तस्मात् मातृस्वरूपस्य जलस्य, मातृस्वरूपं नाम पवित्रं, तादृश जलस्य चिन्तनं विशिष्य वेदांगेषु संहिता ज्योतिषे दकारगलः इति अध्याये एतत् प्रतिपादितं वर्तते। एवं हि जलविषये चिन्तनं पश्यन्तु। शिवानः सन्तु वार्षिकी इति अथर्ववेदस्य वचनं। नाम एतत् यत् वृष्टेः जलमस्ति तद् अत्यन्तं पवित्रजलम् इति। एवमेव अस्माभिः इदानीं येषु दिनेषु तत्र तत्र लिख्यते डोंट वेस्ट वाटर इत्यादिकं, परन्तु एतत् अस्य आरम्भः वेदकालात् वेदेषु एव दृश्यते। यथा यजुर्वेदस्य मा आपो हंसि, नाम तत्र जलस्य दुरुपयोगः न स्यात् इति एकः चिन्तनस्य अयं विचारः भवतां पुरस्तात् उपस्थापयामि। यत् पूर्वं प्रायः तत्र जलसमस्या नासीत्, प्रभूता जलराशिः आसीत् समाजे, तथापि तैः जलविषयस्य सूक्ष्मातिसूक्ष्मचिन्तनं तत् कृतं। तदेव अस्माभिः एतादृशवचनेषु दरीदृश्यते। तस्मात् जलविचारः अत्र प्रस्तूयते। एवमेव नास्ति, जलस्य मूलं किं? जलस्य मूलं नाम वृष्टिमूला, वृष्टिः एव मूलम्। एवमेव जलस्य उपयोगः कृषिः, नाम वृष्टिमूला कृषिः सर्वा, वृष्टिमूलञ्च जीवनं। तस्मादादौ प्रयत्नेन वृष्टिज्ञानं समाचरेत् इति जलस्य वृष्टेः चिन्तनमपि अस्माकम् आचार्यैः विशिष्य संहिता ज्योतिषे कृतं वर्तते। जलस्रोतः तत्र प्रायः 9 प्रकारक जलस्रोतः अथवा जलप्रकाराः अथर्ववेदेषु उक्ताः। यथा परिचरा आपः इति कश्चित् जलप्रकारः, हेमवती, वर्षा, सनिष्यदा, अनूप्या, धन्वन्या, कुंभोभिरावृता, अनभ्रयः, उत्सया इति 9 प्रकारक जलराशिः दर्शिता वेदेषु, विशिष्य अथर्ववेदे। नाम एतद् एकं तु प्राकृतिक जलसंपदा। हेमवती नाम पर्वतात् यत् जलं निस्सरति, हेमवती। वर्षा नाम वृष्टिजलं। सनिष्यदा शीघ्र गतिः यत्र जलस्य दृश्यते तादृशं प्रभूतं जलम्। अनूप्या नाम अनूप्य देशे, अनूप्य देशो नाम भूमिप्लवाः यत्र भवन्ति तस्मिन् देशे यत् जलम् अस्माभिः दृश्यते तद् अनूप्य देशजलं, तस्य अनूप्या इति नाम। धन्वन्या नाम मरुस्थली, नाम अनूप्या नाम यत्र भूमिप्लवः यत्र दृश्यते। अनूप्या नाम जल प्रकारः। प्लवो नाम कः? प्लव शब्दः नाम दलदल, नाम यत्र समतला नास्ति। इंग्लिश अल्ली यत्र तत्र सस्यानाम् अभिवृद्धिः यत्र न भवितुमर्हति इत्यस्मिन् अर्थे वा? न न न, यत्र भूमिप्लवः वक्तुं न शक्यते। ಅಂದ್ರೆ ಸಮತಲ ಭೂಮಿ ಅಲ್ಲ, ಮೇಲೆ ಕೆಳಗೆ अनीवल लैंड्स, तत्र यत् जलं प्राप्यते तस्य। एवमेव कुंभोभिरावृता नाम घटपूरितं जलम्। अनभ्रयः नाम यन्त्रमाध्यमेन प्राप्तम्, इदानीम् अस्माभिः बोर्वेल् इत्यादि माध्यमेन यत् जलं प्राप्यते। एवमेव उत्सया नाम तडागादिषु, कूपतडागादिषु यत् जलं प्राप्यते
तद् एवं प्रकारेण अथर्ववेदे नवप्रकारकं जलं तत्र जलप्रकाराः उक्ताः सन्ति। जलविषये यदि वयं पश्यामः, पश्यन्तु विश्वे यदि अस्माभिः दृष्टिपातः क्रियते, प्रायः चैनादेशे यांग्सिकियांग् हुयांग्पो इति नदीद्वयम्, एवमेव रष्या देशे तु वोल्गा, इंग्लैंड देशे थेम्स, अमेरिका देशे मिसिसिटी और एवं अमेज़ान, इराक देशे तु यूक्रेटिस टाइग्रिस, एवमेव इजिप्ट देशे नाइल। परन्तु यदि विश्वपटले भारतस्य यदि चित्रं वयं पश्यामः तर्हि अनेक प्रकारक नद्यः, मातृस्वरूपाः नद्याः अस्माभिः सर्वत्र द्रष्टुं शक्यन्ते। यथा गंगा, यमुना, सिंधु, सरस्वती, नर्मदा, तपती, ताम्रपर्णी, गंडकी, कोसी, काली, गोग्रा, तुंगभद्रा, मेघना इत्यादि नैकाः नद्यः अस्माकम् अक्षिपथम् आयान्ति। एतदेव वैशिष्ट्यम्। एवं सत्यपि मया अयं विषयः अत्र किमर्थं प्रस्तुतः, एवं सत्यपि आचार्यैः जलविषयक चिन्तनं तदा कृतं यदा अस्माकं समीपे, अस्माकं सन्निकटे प्रभूतं वस्तु यदि उपलब्धं वर्तते तर्हि तस्य रक्षणार्थं कथं वा चिन्तनं भवेत्। नाम एतद् इदं दर्शयति यत् अस्माकम् आचार्याणां दूरदृष्टिरेव दर्शयति। एवमेव वृक्षायुर्वेदः, यत्र प्रभूत अरण्यादिकम् आसीत्, कापि समस्यापि नासीत्, तथापि तैः वृक्षायुर्वेदस्य विचारः कृतः। प्रभूता जलराशिः यत्र आसीत्, उपलब्धा आसीत्, तस्मिन् काले अपि तैः भविष्यचिन्तनं कृत्वा तस्य जलरक्षणविषये अपि तैः चिन्तनं कृतं, यदद्य अस्माकम् अद्यतन समाजे तस्य प्रासंगिकता वर्तते इति एव मम अत्र कथनस्य तात्पर्यः। इदानीं यद् मया अत्र अंशः स्वीकृतः वर्तते सः दकार्गलविचारः इति। सः दकार्गलविचारः नाम उदकं नाम जलम्, अर्गला नाम शिरा। यथा रक्तवाहिन्यः अस्माकं शरीरे भवन्ति तथैव पृथिव्यामपि जलवाहिन्यः सन्ति, तस्य शिरा अर्गला इत्युच्यते। तर्हि तस्य शब्दः नाम दल्दल्, नाम यत्र समतला नास्ति, यत्र सस्यानाम् अभिवृद्धिः यत्र न भवितुमर्हति इत्यस्मिन् अर्थे वा? न, यत्र भूमिप्लवः तत्र यत् जलं प्राप्यते तस्य एवमेव कुम्भोऽपि नामूता नाम घटकुपितं जलम् अनभ्ययः नाम यन्त्रमाध्यमेन प्राप्तम्। इदानीम् अस्माभिः बोर्वेल् इत्यादि माध्यमेन यत् जलं प्राप्यते, एवमेव उत्सया नाम तडागादिषु, कूपतडागादिषु यत् जलं प्राप्यते तद् एवं प्रकारेण अथर्ववेदे नवप्रकारकं जलं, तत्र जलप्रकाराः उक्ताः सन्ति। जलविषये यदि वयं पश्यन्तु विश्वे यदि अस्माभिः दृष्टिपातः क्रियते, प्रायः चैनादेशे यांग्सिकियांग् हुयांग्पो इति नदीद्वयम्, एवमेव रष्या देशे तु वोल्गा, इंग्लैंड देशे थेम्स, अमेरिका देशे मिसिसिटी और एवं अमेज़ान, इराक देशे तु यूक्रेटिस टाइग्रिस, एवमेव इजिप्ट देशे नाइल। परन्तु यदि विश्वपटले भारतस्य यदि चित्रं वयं पश्यामः तर्हि अनेक प्रकारक नद्यः, मातृस्वरूपाः नद्याः अस्माभिः सर्वत्र द्रष्टुं शक्यन्ते। यथा गंगा, यमुना, सिंधु, सरस्वती, नर्मदा, तपती, ताम्रपर्णी, गंडकी, कोसी, काली, गोग्रा, तुंगभद्रा, मेघना इत्यादि नैकाः नद्यः अस्माकम् अक्षिपथम् आयान्ति। एतदेव वैशिष्ट्यम्। एवं सत्यपि मया अयं विषयः अत्र किमर्थं प्रस्तुतः, एवं सत्यपि आचार्यैः जलविषयक चिन्तनं तदा कृतं यदा अस्माकं समीपे, अस्माकं सन्निकटे प्रभूतं वस्तु यदि
उपलब्धं वर्तते तर्हि तस्य रक्षणार्थं कथं वा चिन्तनं भवेत् नाम एतत् इदं दर्शयति यत् अस्माकम् आचार्याणां दूरदृष्टिरेव दर्शयति एवमेव वृक्षायुर्वेदः यत्र प्रभूत अरण्यादिकम् आसीत् कापि समस्या नासीत् तथापि तैः वृक्षायुर्वेदस्य विचारः कृतः प्रभूता जलराशिः यत्र आसीत् उपलब्धा आसीत् तस्मिन् काले तैः भविष्यचिन्तनं कृत्वा तस्य जलरक्षणविषये अपि तैः चिन्तनं कृतं यदद्य अस्माकम् अद्यतन समाजे तस्य प्रासंगिकता वर्तते इति एव मम कथनस्य तात्पर्यः। इदानीं यत् मया अत्र अंशः स्वीकृतः वर्तते सः दकारगलविचारः इति। सः दकारगलविचारः नाम उदकं नाम जलम् अर्गला नाम शिरा। यथा रक्तवाहिन्यः अस्माकं शरीरे भवन्ति तथैव पृथिव्यामपि जलवाहिन्यः सन्ति तस्य शिरा अर्गला इति उच्यते। तर्हि तस्य भूमि प्रदेशस्य लक्षणानि दृष्ट्वा कुत्र अस्माभिः जलं प्राप्तुं शक्यते इति चिन्तनं दकारगल अध्याये आचार्यैः वराहमिहिराचार्यैः कृतं। तस्य एका परियोजना अत्र विदर्भ रीजन बेस्ड ऑन इंडियन दकारगल सिस्टम इति मया उक्तं। विदर्भ रीजन नाम महाराष्ट्र प्रदेशेषु विदर्भ एकः प्रदेशविशेषः यत्र 11 जनपदाः सन्ति। तत्र प्रायः महाराष्ट्रेषु अत्यन्तं न्यून जलस्रोतः सन्ति नाम तत्र ड्राट एरिया इत्युच्यते सः प्रदेशः सः एव एतदर्थं स्वीकृतः अनुसन्धानार्थं। तर्हि तस्य प्रदेशविशेषस्य भौगोलिकस्थितिः अत्र दर्शिता अग्रे पश्यन्तु दृश्यते वा? तर्हि एतानि लक्षणानि वराहमिहिराचार्यैः दकारगलाध्याये दर्शितानि सन्ति। तत्र तैरुक्तं धार्म्यं यशस्यं च वदाम्यतोऽहं दकारगलं येन जलोपलब्धिः पुंसां यथाङ्गेषु शिरास्तथैव क्षितावपि प्रोतन्नति निम्न संस्थाः इति दकारगलाध्यायस्य प्रारम्भे तैरुक्तम् एतादृश चिह्नैः यावन्मानं जलं वै धरणिगतं ज्ञायते यैश्च चिह्नैः। नाम एतानि चिह्नानि नाम वेतसां वृक्षाः एवमेव पिपीलिकादि मण्डूकादि विशेषाः जीवविशेषाः एवमेव सर्प निवासादि क्षेत्रं वल्मीकः एवं रीत्या एतादृश चिह्नानि यस्मिन् प्रदेशे दृश्यन्ते तस्मिन् प्रदेशे अवश्यमेव जलस्रोतः अथवा भूगर्भे जलम् अवश्यमेव प्राप्यते इति तत्र स्पष्टतया निर्दिष्टं वर्तते। अग्रे एवमेव पश्यन्तु भारतीय ज्ञानपरम्परा यदुच्यते अहम् एवं मन्ये भारतीय ज्ञानपरम्परा या ग्रन्थबद्धा अस्ति ततोप्यधिका कदाचित् अस्माकं श्रुतिपरम्परा इत्युच्यते खलु। नाम श्रुतिपरम्परा तादृशपरम्परा या व्यावहारिकी अस्ति परन्तु कदाचित् ग्रन्थबद्धा न स्यात्। तादृशविषयाः ये अद्यापि समाजे वर्तन्ते तेपि अस्माभिः अद्य स्वीकृताः सन्ति। नाम एवं प्रकारेण यत् वैष्णिक इत्युच्यते एवमेव राड् माध्यमेन अपि जलस्य ज्ञानं कर्तुं शक्यते। नाम तत्र प्रमाणानि नोपलभ्यन्ते परन्तु प्रमाणं नास्ति परन्तु अस्य अद्यापि समाजे तस्य उपयोगः दृश्यते। तस्मादेव इदमत्र दर्शितमस्ति। अग्रे एवमेव पेण्डुलम् इति माध्यमेन अपि जलज्ञानं क्रियते अद्यापि क्रियते। कदाचित् प्रायः 80-90% यावत् तेन
तस्य जलज्ञानस्य फलितांशोऽपि प्राप्यते, परन्तु आचार्याः अस्य मया एतावत् प्रमाणं ग्रन्थबद्धं न प्राप्तं, परन्तु ज्ञानपरम्परा इति अस्माभिः भारतीय ज्ञानपरम्परा या अस्ति, मौखिकी परम्परा, समाजे अद्यापि एतादृश प्रक्रियया जलज्ञानं क्रियते। एवमेव पेण्डुलम् इति माध्यमेन अग्रे एतत् पश्यन्तु, नारिकेलफलम् अनेनापि समाजे ये सन्ति विशिष्टाः, ते बोर्वेल् पायिण्ट् वा भवतु, यत्र जलं नास्ति तस्मिन् प्रदेशे कुत्र जलं भवेत् इति चिन्तनम् अनेन माध्यमेन अपि ते कुर्वन्ति अग्रे। एवमेव अत्र पश्यन्तु केचन इदानीं ये एतत् कुर्वन्ति ते किं भवता पृष्टाः केन विषया एवं कुर्वन्ति? पृष्टाः आचार्य इदानीं नालिकेलं स्वीकृत्य गच्छामि, तत्र किम् एतैः अनुभूयते, येन एते अत्र भवति न भवति इति वदन्ति। एवमेव तदर्थमेव ते पृष्टाः आचार्याः, तैः एतदुक्तं, तैः एका साधना क्रियते, तेन किमपि एकं विशिष्यं बलं तैः प्राप्यते, या शक्तिर्या प्राप्यते, नाम तैः अन्तिमतया इदमेव उच्यते, एतत् भगवतः अनुग्रहवशात् इति तैः उच्यते। मया पृष्टं, परन्तु नारिकेलस्य प्रयोजनमस्ति, यत्र जलं भवेत् तत्र नारिकेलस्य उपरितरभागः सः उपरि नाम ऊर्ध्वम् आगच्छति, तत्र जलम् अस्ति, नाम ऊर्ध्वम् आगच्छति। उच्चावचनं कदाचित् अनुभूयते इति अस्माभिः पृष्टं, यत्र हैड्रालजिस्ट् न भवति, भूगर्भशास्त्रवेत्ता यत्र न भवति, तस्मिन् अवसरे अहोगरादिक्षेत्रेषु अरण्यप्रदेशेषु एवमेव नारिकेलमेव हस्ते दत्त्वा यथा पारम्परिकव्यवस्था अस्माकं विशिष्टं ज्ञानं न वर्तते, भगवन्तं सम्प्रार्थ्य अस्माभिः इयं पद्धतिः अवगम्यते इति उक्तम्। तदर्थम् आचार्याः मया पूर्वमेव उक्तम्, अस्य रेफरेन्स् दातुं न शक्यते, ग्रन्थबद्धं नास्ति, परन्तु समाजे प्रचलनमस्ति। भारतीय ज्ञानपरम्परा या अस्ति, कदाचित् मौखिकी परम्परा, सा अत्र अनुवर्तते, तस्य प्रयोजनमपि समाजे दृश्यते, परन्तु कुत्रापि ग्रन्थबद्धं नास्ति। एतादृश कदाचित् गोष्ठ्यां या आयोजनेन तादृशप्रकारकज्ञानम् आचार्याणां भवतां मार्गदर्शनेन कदाचित् अस्माभिः ग्रन्थबद्धं कर्तुं शक्यते वा इति प्रश्नः एव उपस्थापितः मया। नाम एतादृश चिन्तनेनैव एतत् फलीभूतं कर्तुं शक्यते, अन्यथा नैव। सत्यं, तत्र एतत् मया पृष्टं, तत्र ये विषयाः ग्रन्थेषु प्रतिपादिताः वर्तन्ते, तान् विषयान् स्वीकृत्य अद्य यत्र भवति अत्र न भवति इत्यादि अस्माभिः even empirical substantiation is very good. तदर्थं तत्र बहुभिः सह भवता बहुत्र कर्तव्यं, प्राजेक्ट् अपि स्वीकृतमस्ति खलु, तर्हि थियरिटिकल् एविडेन्स् इति कदाचित् वक्तुं शक्यते, कदाचित् एम्पिरिकल् एविडेन्स् इति वक्तुं शक्यते। अत्र न भवति इत्युक्ते चेत् तत्र भवति न वा इति अस्माभिः द्रष्टव्यम्। यदि तत्र भवेत् तर्हि तत्र स्फटिकाः स्यात्। अतः तादृश परीक्षणम् अस्माभिः क्रियते चेत् तेन लाभो भवति इत्यत्र तात्पर्यम्। अस्तु धन्यवादः आचार्याः। अवश्यमेव भवतां या सूचना दत्ताः सन्ति ताः अवश्यमेव अस्मिन् परियोजनायाम् अनुपाल्यन्ते। अत्र अनेन प्रसादरोत्तमे महोदयेन आचाराः कीदृशाः सन्ति इति प्रथमं तत्र प्रतिपाद्य सः अस्ति। यथा श्रीमद्भिः भवद्भिः उक्तं, तत्र एतयोः द्वयोः सम्मेलनं एम्पिरिकल् दृष्ट्या कथं वर्तते इत्यपि अनुशीलनं करणीयं। तत्र प्राजेक्ट् मध्ये भवता एतस्मिन् विषये दृष्टिः सारणीया इति आचार्याणां अवश्यम् अतः एवं
वेदस्मृतिः सदाचारः स्वस्य च प्रियमात्मनः इति यत् वर्तते तत्र सदाचाररूपे एताः प्रयोगाः वर्तन्ते इति येषामपि कदाचित् वैज्ञानिकता भवत्येव इति अस्माकं चिन्तनं तत्र कीदृशी वैज्ञानिकता अस्ति इत्यत्र अन्वेषणं करणीयं गवेषणीयं अग्रे ताः अंशाः लक्षणाः तथा एतसां वृक्षाः समूहः एवमेव जम्बू इत्यादि वृक्षाः बृहत्संहितायां विद्यमानमस्ति तत्र वेद जम्बू औदुम्बर अर्जुन सिन्धुवार बदरी पलाश वेल कपिल शोणक सप्तवर्गयो नैके वृक्षाः हरिद्र गुल्म शमी कंटक इत्यादि नैके वृक्षाः दर्शिताः ते सर्व चिह्नानि तदर्थमेव ग्रन्थे उक्तं यावन्मानं जलं वै धरणितलगतं ज्ञायते यैश्च चिह्नैः चिह्नानि नाम लक्षणानि तत्र भौगोलिक लक्षणानि कदाचित् भूमेः समतलत्वं तत्र स्थिताः वृक्षाः वल्मीकादि चिह्नानि तत्र कीटमण्डूकादि विशेष जन्तूनां स्थितिः एवं प्रकारेण यानि लक्षणानि दर्शितानि तान् लक्षणान् अनुसृत्य धरणिगतं यावन्मानं वै धरणितलगतं ज्ञायते यैश्च चिह्नैः इति एतावत् एवम् अग्रे एवम् अस्माभिः प्रात्यक्षिकरूपेण अपि तत्र कार्यं कृतं तत्र लिखितमपि अस्ति तत्र तस्य वृक्षस्य पार्श्वे यथा बृहत्संहितायां दर्शितं तथैव अस्माभिः प्रत्यक्षतया तत्र जलस्य तत्र वापि अस्माभिः दृष्टा तत्र प्रभूता जलराशिरपि वर्तते एवं प्रकारेण अस्य प्रयोजनं किम् इति एकः प्रश्नः एवं प्राचीन ग्रंथोक्त लक्षणेषु यदि अद्य तत्तत् क्षेत्रे लक्षणानाम् अनुसन्धानं कृत्वा यदि जलं प्राप्यते तर्हि यत्र जलस्य अभावः वर्तते तद्देशे तादृश वृक्षाणाम् आरोपः यदि क्रियते कदाचित् धरणितलगतं जलस्य वाटर टेबल इति वदामः कदाचित् उपरि आगन्तुं शक्यते वा इति अपि जिज्ञासा अत्र मया प्रस्तूयते एतत् फैण्डिङ्ग् नास्ति आचार्याः अत्र जिज्ञासा मया उपस्थाप्यते अस्य प्रयोजनं यदि एतादृश चिह्नानि यत्र दर्शितानि तदस्माभिः 100% प्राप्तं चेत् तादृशवृक्षाणां यत्र जलस्याभावः दृश्यते तत्र वृक्षारोपणं क्रियते चेत् कदाचित् धरणितलगतं जलम् उपरि आगच्छेत् वा इति प्रश्नः इति जिज्ञासा नाम अस्य प्रयोजनम् एवं स्यात् वा इति ममापि मनसि सन्देहः अस्ति नाम अस्य प्रयोजनं तु स्यादेव केवलं आचार्यवचनम् अद्य अस्माभिः प्रासंगिकता दर्श्यते परन्तु तस्य प्रयोजनं एवं प्रकारेण यदि भवति तर्हि अस्य सर्वेषामपि मार्गदर्शनेन एतत् कार्यम् अस्माभिः कर्तुं शक्यते इति एका जिज्ञासा पुनः अहम् उपस्थापयामि नाम एतादृश अवसरः प्रदत्तः अस्ति अत्र विश्ववैदिकसम्मेलनं वैदिकविश्वविद्यालये वेङ्कटेश्वरस्य क्षेत्रे तर्हि इतः किमपि एतादृशी जिज्ञासा अथवा एतादृशप्रश्नानां समाधानं यदि प्राप्यते एतत् सर्वं लोककल्याणार्थमेव भवेत् इति एव अत्र अहं जिज्ञासां प्रकटयामि एवं दर्शितलक्षणानि अनुसृत्य अस्माभिः प्रायः अनुसन्धानं जायमानं वर्तते अत्र 70% यावत् अस्माभिः अत्र रिजल्ट् प्राप्तं लक्षणद्वारा एवम् अग्रे तत्र अयमपि जम्बूफलस्य वृक्षः तत्रापि अस्माभिः जलं दृष्टं परन्तु अयमपि एकः प्रश्नः पुनः जिज्ञासा नाम यत्र जलमस्ति तत्र कदाचित् लक्षणानि न दृष्टानि
एतद् अस्माभिः अनुभूतं यत्र जनप्रभूतं वर्तते तत्र कदाचित् आचार्योक्तलक्षणानि न दृष्टानि। अयमपि एकः प्रश्नः तत्रापि किं भवितुमर्हति इत्यादि नैके विचाराः अनुसन्धाने अस्माभिः अयं प्रश्नः आगतः। तदर्थमेव अहमत्र एतद् उपस्थापितवान्। परन्तु यद् अस्माभिः अनुसन्धानद्वारा प्राप्तं तदपि भवतां पुरस्तात् अत्र प्रस्तावितं वर्तते। एवं प्रकारेण दकारविचारः प्रस्तुतः आचार्यैः अत्र विश्ववैदिकसम्मेलने मह्यं दकारदल इति विषयम् उद्दिश्य प्रस्तोतुम् आचार्यैः अवसरः प्रकल्पितः। तदर्थम् अहम् आचार्य मद्गुरवः भवन्ति आचार्य राणे सदाशिवमूर्ति महोदयाः तेभ्यः आदरार्थं कृतज्ञं व्याहरामि। एवमेव काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः सज्जनाः सन्तु निर्भयाः। एवम् उक्त्वा वचांसि विरमामि। धन्यवादाः। सत्राध्यक्षाणां मध्ये वाक्यप्रयोगं इच्छामि। वस्तुतः प्रसादगौतम महोदयः त्रिस्कन्धज्योतिषनिपुणः ज्योतिषग्रन्थान्तर्गतविषयः भवति बृहत्संहिता। प्रश्नः एव समर्थनार्थमेव मम प्रयासः। अतः बृहत्संहितायां तावत् दकारगणस्य विषये नैके अध्ययनं कुर्वन्ति लोके बृहत्संहितागतदकारगणस्य विषये। परन्तु आक्षिकाध्ययनमेव तैः क्रियमाणं वर्तते, न तु समग्राध्ययनं। समग्राध्ययनविधिः कथं भवति इत्यत्र दकारगणाध्यायस्य पूर्वे विद्यमानाध्यायानाम् उत्तराध्यायानामपि समग्राध्ययनं क्रियते चेदेव दकारगणाध्यायस्य तावत् सार्थकता भवति। प्रायशः तत्र दशोत्तरद्विशतलिङ्गानि तत्र प्रदर्शितानि जलसम्पादनार्थं। एतेषां पृथक् पृथक् दर्शनं नैव, तत्र समग्ररूपेण अध्ययनं करणीयं। तदानीमेव भवान् दकारगणनिपुणः भविष्यति। अतः अस्माकम् आशा तथैव आशीश्च एवं वर्तते। तत्र भवान् भारतदेशे अग्रिमकाले तत्र उत्तमदकारगणनिपुणः भवतु, एतेषां सर्वेषाम् अध्ययनं करोतु इति। धन्यवादः। अनुग्रहीतोऽस्मि आचार्य। तत्र एतत् अब्सर्वेशन् इति स्थाप्यते। प्रत्येकस्मिन् 15 फीट् 11 फीट् 20 फीट् इति रूपेण पानीयम् उपलभ्यते इति तत्र अहं पश्यामि। तत्र क्वचित् प्रदेशे एवं भवति इति, क्वचित् प्रदेशे एव एवं भवति चेत् तेन पूर्णस्थापितं स्यात्। इमे वृक्षाः यत्र यत्र उपलभ्यन्ते तत्र तत्र एवं भवति वा इति अस्माभिः अन्वेषणीयम्। यतोहि स्थलप्रदेशे अत्र स्यात् किलोमीटर् द्वये अन्यदेव स्यात्। एवं रूपेण क्वचित् भवति वा इति द्रष्टव्यम्। अपि च तत्र केषां वृक्षाणां मूलानि शक्तिवन्ति भवन्ति इति तु अस्माभिः अवगम्यते। तत्र पानीयस्य आकर्षणे वा पानीयस्य स्थापने वा रूपेण भेदः अवश्यं भवत्येव। तत् तैः सह अस्माभिः क्रियते चेत् ततोपि लाभः स्यात् इति सूचना भवति। एकमपि योजयितुम् इच्छामि। वस्तुतः भवता एकः विषयः प्रतिपादितः। वृक्षारोपणेन तत्र उदाहरणार्थं सिन्धुवारवृक्षः अस्ति। सिन्धुवारवृक्षस्य आरोपणेन तत्र तस्य वृद्धिः भवति जलमस्ति इति वयं निरूपयितुं शक्नुमः न वा। परन्तु यथा मानवानाम् आरोग्यं तथैव वृक्षाणामपि आरोग्यं। यत्र जलस्य भूरिशः जलं लभ्यते तत्र सिन्धुवारवृक्षस्य वृद्धिः अन्यथा भवति। यत्र जलं नास्ति तत्र वयं तस्य आरोपणं कुर्मश्चेत् अस्माभिः दीयमानजलेन वृद्धिर्भवति तस्य, न तु तत्र सहजवृद्धिः। अतः तावत्
यत्र भूमिशः एतादृशवृक्षाः वेदस्य वृक्षाः सन्ति वेदस्य वृक्षाणां भूयस्सं यत्र वर्तते तत्र वृष्टिः तत्र जलं लभ्यते परन्तु वेदस्य वृक्षप्रीत्या इदानीं तत्र प्रवेशद्वारा सकाशे तत्र एस्वी विश्वविद्यालयस्य प्रवेशद्वारे वेदस्य वृक्षाणाम् आरोपणं कृतवन्तः तत्र जलं न भवति अतः एवरीत्या तत्र सहजतया यत्र वृद्धिः एतेषां वर्तते तत्र जलस्य उपलब्धिः भवति तत्र सिन्धुवारवृक्षः अहं बाल्ये दृष्टवान् अस्माकं गृहप्राङ्गणे एव प्रायशः सिन्धुवारवृक्षस्य उन्नतिः सप्तपदात्मकम् अथवा अष्टपदात्मकं भवति परन्तु सिन्धुवार नाम वागति निर्गुण्डी कृष्ण सिन्धुवार कृष्णवृक्षः श्वेतवृक्षः तावत् सिन्धुवारः वर्तते अतः द्विधा भेदः अस्ति परन्तु प्रायशः सिन्धुवारवृक्षस्य तत्र उन्नतिः प्रायः सप्तपदात्मकम् अष्टपदात्मकमेव भवति इति वदन्ति परन्तु अस्माकं गृहे पञ्चविंशतिपदात्मक तत्र उन्नतिः वर्तते तस्य वृक्षस्य पार्श्वे एव तत्र कूपः वर्तते महान् कूपः अस्ति तस्य बलेन भवति एतस्य वृक्षस्य वर्तते अतः तत्र सिन्धुवारवृक्षदर्शनेन अस्माभिः कर्तुं शक्यते एवमेव अन्यवृक्षाः अस्तु आचार्यः प्रशंसनीयविषयः मम सौभाग्यं यत् परियोजना इदानीं जायमाना वर्तते not yet submitted so I will definitely include the suggestions from your side I will include in that project and I will follow your advices also क्षम्यताम् अहं ज्ञातुम् इच्छामि कि भवता प्रायोगिकं कथनादिकमपि कृतं तत् प्रायोगिकम् अध्ययनं I got a project Indian Knowledge System AICT through that the project title is a survey of natural water resources भवतु एवं खननादिकं कार्यमपि एतत् अनुसृत्य कृतं वा एवं कृतं सर कति स्थले अस्ति अस्माभिः एतावता 135 प्रदेशे गत्वा कृतं तत्र 11 डिस्ट्रिक्ट्स् सन्ति विदर्भप्रदेशे तत्र 9 डिस्ट्रिक्ट्स् इदानीं कवर् अभवत् टोटल् अस्माकं टार्गेट् अस्ति 170 to 200 सैम्पल्स् मया अपि भवतः परीक्षणं कृतमस्ति मया अपि अनुभूतः अक्षरं सत्यं प्राप्तं मया यत् पठितमस्ति गुजरातप्रदेशे उत्कलप्रान्ते जलाभावः भवति तत्र अस्माकं दुर्बलमस्ति एतत् लक्षणम् अनुसृत्यैव मया उपकरणादिकं कार्यं तत् तथा मया सत्यं प्राप्तं भवतामपि प्रदर्शनम् आवश्यकमस्ति धन्यवादः